श्री महालक्ष्मी विशेष षोडश उपचार पूजा विधानम्। पूर्वोक्त एवं गुण विशेषेण विशिष्टायां शुभतिथौ श्री महालक्ष्मी अनुग्रह प्रसाद सिद्ध्यर्थं श्री महालक्ष्मी प्रीत्यर्थं श्री सूक्त विधानेन ध्यान आवाहनादि षोडश उपचार पूजां करिष्ये। ध्यानम्। या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गंभीरा वर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणकचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सहस्रदलपद्मस्य कर्णिकावासिनीं परां शरत्पार्वणकोटीन्दुप्रभाजुष्टकरां वरां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभां शोभां मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां रम्यां सुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभां। ध्यानेनानेन तं ध्यात्वा चोपचारैः सुसंयुतः श्री आदिलक्ष्मीः द्विभुजां च द्विनेत्रां च साभयां वरदान्वितां पुष्पमालाधरां देवीम् अम्बुजासन संस्थितां पुष्पतोरण संयुक्तां प्रभामण्डलमण्डितां सर्वलक्षण संयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवीं मुकुटीचारुबन्धनां सौन्दर्यनिलयां शक्तिम् आदिलक्ष्मीम् अहं भजे। श्री सन्तानलक्ष्मीः जडामकुटसंयुक्तां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्जुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामर अस्ताभिः सेवितां पार्श्वयोर्द्वयोः भालसेनानि सङ्काशां करुणापूरिताननां महाराज्ञीं च सन्तानलक्ष्मीम् इष्टार्थसिद्धये। श्रीगजलक्ष्मीः चतुर्भुजां मगालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभणयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं करद्वये चाब्जं ददतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमगं भजे। श्रीधनलक्ष्मीः किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेद्धनलक्ष्मीं मनोहरां। श्रीधान्यलक्ष्मीः वरदाभयसंयुक्तां किरीटमकुटोज्ज्वलाम् अम्बुजं चक्षुशालिं च कदम्बफलद्रोणिकां पङ्कजं चाष्ट अस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमत्तां मनोहारिरूपां धान्यश्रियं भजे। श्रीविजयलक्ष्मीः अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशीं च किरीटमकुटोज्ज्वलां श्यामाङ्गीं कोमलाकारां सर्वाभरणभूषितां खड्गं पाशं तदा चक्रमभयं सव्य अस्तके केटकं चाङ्कुशं शङ्खं वरदं वाम अस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां
हंसारूढां स्मरेद्देवीं विजयां विजयप्रदे श्रीधैर्यलक्ष्मीगे अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तप्तकाञ्चनसङ्काशां किरीटमकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्नवीतहरां शुभाम् अभयं वरदं चैव भुजयोः सव्यवामयोः चक्रं शूलं च बाणं च शङ्खं चापं कपालकं दधतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे श्री ऐश्वर्यलक्ष्मीगे चतुर्भुजां द्विनेत्रां च वराभयकरान्विताम् अब्जद्वयकरां भोजाम् अम्बुजासनसंस्थितां ससुवर्णकठोराभ्यां प्लाव्यमानां मगाश्रियं सर्वाभरणशोभाढ्यां शुभ्रवस्त्रोत्तरीयकां चामरक्रकनारीभिः सेवितां पार्श्वयोर्द्वयोः आपादलम्बिवसनां करण्डमकुटां भजे ॐ श्रीमहालक्ष्म्यै नमः। ध्यायामि हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह सहस्रदलपद्मस्तां स्वस्थां च सुमनोहरां शान्तां च श्रीगरेकान्तां तां भजे जगतां प्रसूं। ॐ श्रीमहालक्ष्म्यै नमः। आवाहयामि तां आवह जातवेदो लक्ष्मीं मणभगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अमूल्यरत्नखचितं निर्मितं विश्वकर्मणा आसनं च विचित्रं च महालक्ष्मी प्रगृह्यताम्। ॐ श्रीमहालक्ष्म्यै नमः। नवरत्नखचितसुवर्णसिंहासनं समर्पयामि अश्वपूर्वां रथमद्याम् अस्तिनाथप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी जुषताम् पुष्पचन्दनदूर्वादी संयुतं जाह्नवीजलो शङ्खगर्भस्थितं शुद्धं गृह्यतां पद्मवासिनी। ॐ श्रीमहालक्ष्म्यै नमः। पादयोगोपाद्यं समर्पयामि कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिकोपक्वये श्रियं शुद्धं गङ्गोदकमिदं सर्ववन्दितमीप्सितं पापेत्मवह्निरूपं च गृह्यतां कमलालये। ॐ श्रीमहालक्ष्म्यै नमः। हस्तयोगो अर्घ्यं समर्पयामि चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमिं शरणमगं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वामृणे पुण्यतीर्थोदकं चैव विशुद्धं शुद्धितं सदा गृह्यतां कृष्णकान्ते त्वं रम्यम् आचमनीयको। ॐ श्रीमहालक्ष्म्यै नमः। मुखे आचमनीयं समर्पयामि कापिलं दधिकुन्देन्दुधवलं मधुसंयुतं स्वर्णपात्रस्थितं देवी मधुपर्कं गृगाणभोग। ॐ श्रीमहालक्ष्म्यै नमः। मधुपर्कं समर्पयामि ॐ श्रीमहालक्ष्म्यै नमः। पञ्चामृतस्नानं समर्पयामि आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तववृक्षोऽथ बिल्वः तस्य फलानि तपसान्नुदन्तु मायान्तरायाश्च भाग्या लक्ष्मीगे पञ्चामृतसमायुक्तं जाह्नवीसलिलं शुभं गृगाण विश्वजननी स्नानार्थं भक्तवत्सले। ॐ श्रीमहालक्ष्म्यै नमः। शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि उपैतु मां देवसः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे देहसौन्दर्यबीजं च सदा शोभाविवर्धनो कार्पासजं च कमिजं वसनं देवि गृह्यताम्। ॐ श्रीमहालक्ष्म्यै नमः। वस्त्रयुग्मं समर्पयामि क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यगम् अभूतिमसमृद्धिं च सर्वाण्निर्वृद मे गृगात् शीतवायुप्रदं चैव दागे च सुखदं परो कमले गृह्यतां चेदं व्यजनं श्वेतचामरो। ॐ श्रीमहालक्ष्म्यै नमः। व्यजनचामरैर्वीजयामि
गन्धध्वारान्दुरादर्शान्नित्यपुष्टाङ्करीषिणीम् ईश्वरीगुं सर्वभूतानां त्वामिकोपक्वये श्रियो शुद्धिदं शुद्धिरूपं च सर्वमङ्गलमङ्गलं गन्धवस्तूद्भवं रम्यं गन्धं देवी प्रगृह्यताम् ॐ श्रीमहालक्ष्म्यै नमः श्रीगन्धं समर्पयामि मलयाचलसम्भूतं वृक्षसारं मनोहरं सुगन्धियुक्तं सुखदं चन्दनं देवी गृह्यताम् ॐ श्रीमहालक्ष्म्यै नमः रक्तचन्दनं समर्पयामि सिन्दूरं रक्तवर्णं च सिन्दूरतिलकप्रिये भक्त्या दत्तं मया देवी सिन्दूरं प्रतिगृह्यताम् ॐ श्रीमहालक्ष्म्यै नमः सिन्दूरं समर्पयामि कुङ्कुमं कामदं दिव्यं कुङ्कुमं कामरूपिणो अखण्डकामसौभाग्यं कुङ्कुमं प्रतिगृह्यताम् ॐ श्रीमहालक्ष्म्यै नमः कुङ्कुमं समर्पयामि सुगन्धियुक्तं तैलं च सुगन्धामलकीजलं देहसौन्दर्यबीजं च गृह्यतां श्री हरिप्रिये ॐ श्रीमहालक्ष्म्यै नमः सुगन्धितैलं समर्पयामि मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः रत्नस्वर्णविकारं च देहसौख्यविवर्धनो शोभाधानं श्रीकरं च भूषणं प्रतिगृह्यताम् ॐ श्रीमहालक्ष्म्यै नमः आभरणानि समर्पयामि कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियो वासय मे कुले मातरो पद्ममालिनी नानाकुसुमनिर्माणं बहुशोभाप्रदं परो सुरलोकप्रियं शुद्धं माल्यं देवी प्रगृह्यताम् ॐ श्रीमहालक्ष्म्यै नमः पुष्पमालां समर्पयामि मन्दारपारिजातादीन् पाटलीं केतकीं तथा मरुवामोगरं चैव गृहाणाशु नमोऽस्तु ते ॐ श्रीमहालक्ष्म्यै नमः पुष्पाणि समर्पयामि ॐ चपलायै नमः पादौ पूजयामि ॐ चञ्चलायै नमः जानुनी पूजयामि ॐ कमलायै नमः कटिं पूजयामि ॐ कात्यायन्यै नमः नाभिं पूजयामि ॐ जगन्मात्रे नमः जठरं पूजयामि ॐ विश्ववल्लभायै नमः वक्षस्थलं पूजयामि ॐ कमलवासिन्यै नमः नेत्रत्रयं पूजयामि ॐ श्रियै नमः शिरः पूजयामि ॐ महालक्ष्म्यै नमः सर्वाणि अङ्गानि पूजयामि ॐ अनिम्ने नमः ॐ महिम्ने नमः ॐ गरिम्ने नमः ॐ लघिम्ने नमः ॐ प्राप्त्यै नमः ॐ प्राकाम्यै नमः ॐ ईशितायै नमः ॐ वसितायै नमः ॐ आद्यलक्ष्म्यै नमः ॐ विद्यालक्ष्म्यै नमः ॐ सौभाग्यलक्ष्म्यै नमः ॐ अमृतलक्ष्म्यै नमः ॐ कामलक्ष्म्यै नमः ॐ सत्यलक्ष्म्यै नमः ॐ भोगलक्ष्म्यै नमः ॐ योगलक्ष्म्यै नमः आपसृजन्तु स्निग्धानि चिक्लीशवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले वृक्षनिर्यातरूपं च गन्धद्रव्यादिसंयुतं कृष्णकान्ते पवित्रो वै धूपोऽयं प्रतिगृह्यताम् ॐ श्रीमहालक्ष्म्यै नमः धूपं समर्पयामि आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह जगच्चक्षुस्वरूपं च ध्वान्तप्रध्वंसकारणो प्रदीपं शुद्धरूपं च गृह्यतां परमेश्वरी ॐ श्रीमहालक्ष्म्यै नमः दीपं समर्पयामि आर्द्रां यक्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावग नानोपहाररूपं च नानारससमन्वितं नानास्वादुकरं चैव नैवेद्यं प्रतिगृह्यताम् ॐ श्रीमहालक्ष्म्यै नमः नैवेद्यं समर्पयामि ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि
धियो यो न प्रचोदयात् सत्यं त्वारुतेन परिचिञ्चामि अमृतमस्तु अमृतोपस्तरणमसि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृतापिधानमसि उत्तरापोषणं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्धाचमनीयं समर्पयामि शीतलं निर्मलं तोयं कर्पूरेण सुवासितम् आचम्यतां मम जलं प्रसीदत्वं महेश्वरी ॐ श्रीमहालक्ष्म्यै नमः आचमनीयं समर्पयामि तां आवगजादवेदो लक्ष्मीं मनभगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषाणहम् ताम्बूलं च वरं रम्यं कर्पूरादिसुवासितं जिह्वाजाट्यच्छेदकरं ताम्बूलं देवि गृह्यताम् ॐ श्रीमहालक्ष्म्यै नमः ताम्बूलं समर्पयामि नानाविधानि रम्याणि पक्वानि च फलानि तु स्वादुरस्यानि कमले गृह्यतां फलदानि च ॐ श्रीमहालक्ष्म्यै नमः फलानि समर्पयामि हिरण्यगर्भगर्भस्थं हेमबीजं विभावसोः अनन्तपुण्यफलदम् अतः शान्तिं प्रयच्छ मे ॐ श्रीमहालक्ष्म्यै नमः दक्षिणां समर्पयामि सम्राजं च विराजं चाभिर्श्रीर्या च नो गृहे लक्ष्मीराष्ट्रस्य या मुखे तया मासगुं सृजामसि चक्षुर्ध्वं सर्वलोकानां तिमिरस्य निवारणो आर्थिक्यं कल्पितं भक्त्या गृगान्न परमेश्वरी सन्ततश्रीरस्तु समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु ॐ श्रीमहालक्ष्म्यै नमः नीराजनं समर्पयामि नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि नमस्करोमि ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् सद्भावपुष्पाण्याधाय सगज प्रेमरूपिणे लोकमात्रे ददां यद्य प्रीत्या संगृह्यतां सदा ॐ श्रीमहालक्ष्म्यै नमः मन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे पापोगं पापकर्मागं पापात्मा पापसम्भव त्राहि मां कृपया देवि शरणागतवत्सले अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष मां परमेश्वरी ॐ श्रीमहालक्ष्म्यै नमः आत्मप्रदक्षिण नमस्कारान् समर्पयामि उरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोष्टाङ्गमुच्यते ॐ श्रीमहालक्ष्म्यै नमः साष्टाङ्ग नमस्कारान् समर्पयामि ॐ श्रीमहालक्ष्म्यै नमः छत्रम् आच्छादयामि ॐ श्रीमहालक्ष्म्यै नमः चामरैर्वीजयामि ॐ श्रीमहालक्ष्म्यै नमः नृत्यं दर्शयामि ॐ श्रीमहालक्ष्म्यै नमः गीतं श्रावयामि ॐ श्रीमहालक्ष्म्यै नमः आन्दोलिकान् आरोगयामि ॐ श्रीमहालक्ष्म्यै नमः अश्वान् आरोगयामि ॐ श्रीमहालक्ष्म्यै नमः गजान् आरोगयामि समस्तराज्ञीय उपचारान् देव्य उपचारान् समर्पयामि यद्यद्द्रव्यमपूर्वं च पृथिव्याम् अतिदुर्लभं देवभूषाढ्यभोग्यं च तद्द्रव्यं देवि गृह्यताम् सुरासुरेन्द्रादिकिरीटमौक्तिकैः युक्तं सदा यत्तव पादकञ्जनो परावरं पातु वरं सुमङ्गलं नमामि भक्त्या तव कामसिद्धये भवानि त्वं महालक्ष्मी सर्वकामप्रदायिनी सुपूजिता प्रसन्ना स्यान् महालक्ष्म्यै नमोऽस्तु ते नमस्ते सर्वदेवानां वरदासि हरिप्रिये यागदिस्त्वत्प्रपन्नानां सा मे भूयात् तदर्चनात् ॐ श्रीमहालक्ष्म्यै नमः प्रार्थना नमस्कारान् समर्पयामि बोधिबत्वं ब्रह्मरूप अन्धकारनिवारक
इमां मया कृतां पूजां गृह्णस्तेजः प्रवर्धय। ॐ दीपाय नमः इति गन्धाक्षतपुष्पैः सम्पूज्य श्रीमहालक्ष्म्यैर्निवेदयेत्। दीपावली मया दत्तं गृगाणत्वं सुरेश्वरी। आरार्तिकप्रदानेन ज्ञानदृष्टिप्रदा भव। अग्निर्ज्योतिर्रविर्ज्योतिश्चन्द्रज्योतिस्तथैव च उत्तमः सर्वतेजस्तु दीपोऽयं प्रतिगृह्यताम्। ॐ श्रीमहालक्ष्म्यै नमः। आरार्तिकं समर्पयामि। नमस्ते सर्वदेवानां वरदासि हरिप्रिये। यागदिस्त्वत्प्रपन्नानां सा मे भूयात् त्वदर्चनात्। विश्वरूपस्य भार्यासि पद्मे पद्मालये शुभे। महालक्ष्मी नमस्तुभ्यं सुखरात्रिं कुरुष्व मे। वर्षाकाले मघाघोरे यन्मया दुष्कृतं कृतं। सुखरात्रिप्रभातेऽद्यतन्मे लक्ष्मीं व्यपोहतु। या रात्रिः सर्वभूतानां या च देवेष्वस्थिता। संवत्सरप्रिया या च सा ममास्तु सुमङ्गलो। माता त्वं सर्वभूतानां देवानां सृष्टिसम्भवा। आख्याता भूतले देवी सुखरात्रि नमोऽस्तु ते। दामोदरि नमस्तेऽस्तु नमस्त्रैलोक्यमातृके। नमस्तेऽस्तु मघालक्ष्मी राहि मां परमेश्वरी। शङ्खचक्रगदा अस्ते शुभ्रवर्णे शुभानने। मह्यम् इष्टवरं देहि सर्वसिद्धिप्रदायिनी। नमस्तेऽस्तु मघालक्ष्मी महासौख्यप्रदायिनी। सर्वदा देहि मे द्रव्यं दानाय भुक्तिहेतवे। धनं धान्यं धराम् अर्षं कीर्तिम् आयुर्यशस्रियः। तुरगान् दन्ति नः पुत्रान् महालक्ष्मी प्रयच्छ मे। यन्मया वाञ्छितं देवि तत्सर्वं सफलं कुरु। न बान्धन्तां कुकर्माणि सङ्कटान् मे निवारय। न्यूनं वाप्यतुलं वापि यन्मया मोहितं कृतं। सर्वं तदस्तु सम्पूर्णं त्वत्प्रसादान् महेश्वरी। यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतो। मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वरी। यत्पूजितं मया देवी परिपूर्णं तदस्तु ते। अनया श्रीसूक्तविधानपूर्वक ध्यान आवागणादि षोडशोपचार पूजया भगवती सर्वात्मिका श्रीमहालक्ष्मी देवता सुप्रीता सुप्रसन्ना वरदा भवन्तु। अकाल मृत्युकरणं सर्वव्याधि निवारणो समस्त पापक्षयकरं श्रीमहालक्ष्मी पादोदकं पावनं शुभं। श्रीमहालक्ष्म्यै नमः। प्रसादं शिरसा गृह्णामि। ॐ शान्ति शान्ति शान्तिः।